नमस्कारः, सुप्रभातम्। अद्यतनी वार्ताः। आगामिषु 24 घण्टासु राज्यस्य केषुचित् भागेषु कालवैशाखी इत्यस्य प्रभावः स्थास्यति इति सम्भावना वर्तते। दुर्लभः सम्पर्कः। द्वौ भ्रातरौ राज्यद्वयस्य डीजीपी स्तः। एकः पश्चिमबङ्गराज्ये, अपरः गुजरातराज्ये आरक्षिमहानिदेशकरूपेण नियुक्तः। चीनदेशं प्रति भारतस्य प्रतिक्रिया। भारतस्य विदेशमन्त्रालयेन उक्तं यत् अरुणाचलप्रदेशः भारतस्य अभिन्नः अङ्गः अस्ति। आगामिदिनेषु राज्ये ग्रीष्मकालस्य वृद्धिः भविष्यति इत्यस्मिन् विषये जलवायुविभागेन सूचना दत्ता अस्ति। 23-2000तमे वर्षे बाङ्ग्लादेशः विश्वस्य सर्वाधिकप्रदूषितदेशः आसीत्। पाकिस्तानदेशः द्वितीयस्थाने, भारतदेशः तृतीयस्थाने आसीत्। नयागढस्य एकस्मिन् कारावासे बन्दिजनाः एकस्य बन्दिजनस्य उपरि मादकद्रव्याणां कारणेन आक्रमणं कृतवन्तः। भारतेन सह द्वन्द्वः महत् व्ययः भवति। एकस्मिन् मासे कानाडादेशस्य आर्थिकस्थितेः अवनतिः अभवत्। योगगुरुं बाबा रामदेवं पतञ्जलि औषधेन रोगाः चिकित्सिता इति घटनायाम् अग्रिमतिथौ उपस्थितः भवितुं सर्वोच्चन्यायालयेन उक्तम्। अफगानिस्तान देशे पाकिस्तानस्य वायुप्रहारस्य अनन्तरं तालिबान् सङ्घः पाकिस्तानं प्रति प्रबलं प्रत्युत्तरं प्रदत्तम्। रामायणस्य प्रसिद्धः नायकः अरुणगोभिलः आगामिनिर्वाचने प्रार्थी भविष्यति इति श्रूयते। गणशिक्षाविभागेन विशेषकार्ययोजनाः। 8मस्य 9मस्य च बालकबालिकानां योग्यतासूचेः निर्माणं भविष्यति। माल्कानगिरिजिल्लायाः कोलामार्का वने आरक्षिणां माओवादिनां मध्ये अग्निविनिमयेन 4 नक्सल्जनाः मृताः। मथुरा श्रीकृष्णजन्मभूमिविवादविषये मस्जिद् समित्याः याचिका सर्वोच्चन्यायालयेन नाङ्गीकृता। अफगानिस्तान देशे महिलानां दुर्व्यवहारस्य कारणेन ऑस्ट्रेलियादेशः 20-20 शृङ्खलां रद्दम् अकरोत्। पाकिस्तानस्य क्रिकेट् क्रीडाविद् सिद्धाप्रसारणसमये धूम्रपानं करोति स्म। अस्य छायाचित्रम् अन्तर्जालमध्ये प्रचलति। इति वार्ताः। धन्यवादः। जयतु भारतं, जयतु संस्कृतम्।